अहर्निशम् अनेकदं तं भक्तानाम् एकदन्तम् उपास्महे वागीशाद्याः सुमनसः सर्वार्थानाम् उपक्रमे यन्नत्वा कृतकृत्याश्रुस्तन्नमामि गजाननं शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओं नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदायकर्तृभ्यो वंशऋषिभ्यो మాధ్యో మునిభ్యో గురుభ్యః. పాఠం మధ్యలో ఎవరు సందేహాలు అడగండి. పాఠం చివరి అయిపోయిన తర్వాత చివరిలో ఒక 5 నిమిషాలు టైం ఇస్తాను, అప్పుడు మీ సందేహాలు అడగండి. సరే. మునిత్రయం నమస్కృత్య తదుక్తి పరిభావ్య చ వైయాకరణ సిద్ధాంత కౌముదీయం విరచ్యతే. అయం శ్లోకः ह्यः बोधितः. तत्र मुनित्रय शब्देन पाणिन कात्यायन पतञ्जलयः स्वीक्रियन्ते. मुनीनां त्रयं मुनित्रयं नमस्कृत्य नमस्कारं कृत्वा तदुक्तिः तेषाम् उक्तिः तदुक्तिः नाम मुनित्रयस्य उक्तिः वचनानि परिभाव्य च सम्यक् आलोच्य वैयाकरण सिद्धांत कौमुदी व्याकरणम् अधीते वेदवा वैयाकरणाः वैयाकरणानां सिद्धान्ताः वैयाकरण सिद्धान्ताः वैयाकरण सिद्धांतानां कौमुदी एव कौमुदी वैयाकरण सिद्धांत कौमुदी. इयं वैयाकरण सिद्धांत कौमुदी विरच्यते. भट्टोजी दीक्षितः वदति मया विरच्यते इत्यभिप्रायः. अत्र तदुक्तिः परिभाव्य च इत्यत्र परिपूर्वक भूधातोः तिरस्कारः इत्यर्थः वर्तते. अतः परिभाव्य तिरस्कृत्य इत्यपि अर्थः स्वीकर्तुं शक्यते. तदानीं तदुक्तिः इत्यत्र तच्छब्दस्य बुद्धिस्थपरामर्शकत्वात् पाणिनीय सिद्धांत विरुद्धानां वचनानां तिरस्कारः इत्यभिप्रायः. पाणिनीय व्याकरणे मुनित्रयं वर्तते. अतः मुनित्रय उक्तिः सम्यगालोच्य इति एकः अर्थः. पाणिनीय व्याकरण विरुद्धानां सिद्धान्तानां वा अभिप्रायाणां तिरस्कारः इति अन्यः अर्थः. एवं रीत्या भट्टोजी दीक्षितः कौमुदीं व्यरचयत्. तत्र आदौ 14 सूत्राणि वर्तन्ते. एतानि सूत्राणि माहेश्वर सूत्राणि इति वदन्ति. अयुन् रुलुक् एवों अयौच् हयवरट् लण् या मा ङा णा नम् झभै घड़धश जबगड़दश ख फ छ ठ थ चटतौ कपै शशसर हल इति माहेश्वराणि सूत्राणि. तो पूर्वमुक्तं महेश्वरात् आगतानि माहेश्वराणि. माहेश्वराणि सूत्राणि 14 सूत्राणि. एतानि सूत्राणि अनादि संज्ञार्थानि. अण् आदिः येषान्ते अणादयः. अण् अक् अच् इत्यादयः प्रत्याहाराः भवन्ति. तदनन्तरं तद्विधानं दीक्षितः वदति. अतः
एतेषां सूत्राणां प्रयोजनं किम् इति चेत् अनादिसंज्ञा निर्माणमेव प्रयोजनम्। अतः अनादिसंज्ञार्थानि अनादयः संज्ञाः ये वर्तन्ते तदर्थम् एतानि सूत्राणि निर्मितानि। पाणिनिः स्वयं वक्ष्यमाण व्याकरणस्य यादृशस्थितिः वर्णानां यादृशस्थितिः आवश्यकी भवति तद्रीत्या एतेषां सूत्राणां रचनं कृतवान्। अतएव अत्र साधारणतया वर्णानां क्रमः यथा भवति तथा अत्र नास्ति। अनन्तरम् अस्य कारणं किम्? एवं रीत्या क्रमनिर्माणे प्रयोजनं किम् इति अस्माभिः उत्तरत्र अनन्तरं ज्ञायते। अतः एतानि सूत्राणि अनादिसंज्ञार्थानि इत्युक्तवान्। येषाम् अन्त्या इतः अन्ते भवाः अन्त्याः। येषां सूत्राणाम् अन्त्याः अन्ते विद्यमानाः वर्णाः इतः इत्संज्ञकवर्णाः। सूत्रेषु अयुवुण् इत्यत्र नकारः, ऋलुक् ककारः, एवोङ् नकारः, अयौच् चकारः, एवं रीत्या 14 सूत्राणाम् अन्ते कश्चन वर्णः वर्तते, हल् वर्तते। ते वर्णाः सर्वे अपि इत्संज्ञकवर्णाः। इत्संज्ञकवर्णः नाम किम् इति चेत् शास्त्रे यत्किञ्चित् प्रयोजनम् उद्दिश्य, प्रक्रिया विषये शास्त्रे यत्किञ्चित् प्रयोजनम् उद्दिश्य प्रत्ययादिषु आगमादिषु आदेशादिषु धातुषु एवं रीत्या तत्र तत्र केचन वर्णाः निर्दिष्टाः सन्ति। ते वर्णाः इत्संज्ञकवर्णाः। इत्संज्ञकवर्णानां प्रयोजनं किम् इति चेत् शास्त्रप्रक्रियायां यत्किञ्चित् प्रयोजनं भवति। क्वचित् गुणः भवति, क्वचित् वृद्धिः भवति, क्वचित् गुणनिषेधः भवति, क्वचित् सम्प्रसारणं भवति। एवं रीत्या बहुविधानि कार्याणि सन्ति। तादृश कार्याणां प्रवृत्तिर्वा निवृत्तिर्वा, नाम प्रवृत्तिर्वा निषेधो वा, निवृत्तिः नाम निषेधो वा इत्संज्ञकवर्णान् आश्रित्य भवति प्रायशः। अतः इत्संज्ञकवर्णानाम् आवश्यकता वर्तते शास्त्रे। अत्रापि 14 सूत्रेषु एते वर्णाः अन्ते विद्यमानाः इत्संज्ञकवर्णाः सन्ति। एतेषामपि प्रयोजनं पुरतः अग्रे एव स्पष्टीकरिष्यति। येषाम् अन्त्या इतः, अन्ते एतेषां सूत्राणाम् अन्ते एकः वर्णः हल् वर्णः वर्तते। अयुवुण् णकारः, ऋलुक् ककारः, एवं रीत्या। अनन्तरम् असाधारणतया अचः अपि इत्संज्ञां वदति। लण् सूत्रे अकारश्च, लण् अयुवुण् ऋलुक् एवोम् अयौच् अयवरट् लण्। लण् इत्यत्र लकार उपरि अकारः वर्तते। सः अकारः इत्संज्ञकः इति वदति। साधारणतया
చతుర్దశ సూత్రేషు అంతే విద్యమానాః హలః హల్వర్ణాः సంతి పరంతు అత్ర లణ్ సూత్రే అకారः అచ్ లకారోపరి అకారः సచ అకారः ఇత్సంజ్ఞకः इति वदति तस्य प्रयोजनमपि उपरि वदति तद्वाक्यम् आगच्छति तदानीमेव अहमपि वदामि लण् सूत्रे अकारश्च इति नाम चतुर्दश सूत्राणाम् अन्ते विद्यमानानां वर्णानाम् इत्संज्ञकत्वम् अस्ति लण् सूत्रे लकारोपरि विद्यमानस्य अकारस्य अनन्तरं हयवरट् इत्यादिषु अकारः वदति हयवरट् ह य व र ल य म ङ ण एवं रीत्या सर्वत्रापि हलः उपरि अकारः श्रूयते ते सर्वे अकाराः उच्चारणार्थाः लण् सूत्रस्थ अकारं परित्यज्य अन्येषु सूत्रेषु हयवरट् यमगणनम् इत्यादिषु सूत्रेषु विद्यमानः अकारः उच्चारणार्थः उच्चारणसौकर्यं कुत इति चेत् हकारः हल् यकारः रेफः एवं लकारः या मा ङ ण सर्वत्रापि ककारः क ख ग घ ङ इति वदामः वयं परन्तु तत्र ककारस्य उपरि अकारः वर्तते ख तत्रापि उपरि अकारः वर्तते एवं रीत्या सर्वेषु हल्षु उपरि अकारः दृश्यते वस्तुतः अचं विना नाम अकारं विना शिष्टः भागः एव हल् वर्णः क ख ग एवं रीत्या एते वर्णाः हलः परन्तु वयं येन केनापि पृष्टाः हलः वदन्तु इति चेत् किं वदामः क ख ग घ ङ च छ ज झ य एवं रीत्या अकारेण सह वदामः किमर्थं तथा वदामः इति चेत् उच्चारणसौकर्यार्थं केवल हल्मात्र उच्चारणं कष्टतरं भवति क ख ग च छ ज झ एवं रीत्या हल्मात्र उच्चारणं कष्टतरं भवति अकारेण साकं नाम अचा सह उच्चारणं सुलभतरं भवति अत एव हकारादिषु अकारः उच्चारणार्थः इत्युक्तम् हकारादिष्वकारः उच्चारणार्थः अनन्तरं लण् सूत्रस्थ अवर्णेन सह लण् सूत्रे अकारस्य अकारादिष्वकार उच्चारण तद् उत्तरत्र आगच्छति भवतु हलन्त्यम् इति सूत्रम् अत्र वस्तुतः पाणिनीय अष्टाध्याय्यां हलन्त्यम् इति एकमेव सूत्रमस्ति तत्र कुण्डल्यां वर्तते संख्या 1 3 3 1 3 3 एकं तत्र प्रथमाध्याये तृतीयपादे तृतीयं सूत्रं हलन्त्यमिति प्रथमाध्याये तृतीयपादे तृतीयं सूत्रं हल् अन्त्यं हल् अन्त्यम् अनन्तरम् आगच्छति उपदेशे अजनुनाशिक इति सूत्रम् आगच्छति तस्य संख्या प्रथमाध्याये तृतीयपादे
द्वितीयं सूत्रं नाम अष्टाध्यायी रीत्या उपदेशे अजरुणाशिकयित् इति सूत्र अनन्तरं हलन्त्यम् इति सूत्रं वर्तते। अतः अस्मात् सूत्रात् उपदेशे अजरुणाशिकयित् इति सूत्रात् इत् इति पदं हलन्त्यम् इति सूत्रे अनुवर्तते। एवं उपदेशे इति पदमपि हलन्त्यम् इति सूत्रे अनुवर्तते। अतः उपदेशे अन्त्यं हल् इति स्यात् इति सूत्रार्थः। वस्तुतः हलन्त्यम् इति सूत्रस्य अर्थः कः इति चेत् उपदेशे अन्त्यं हल् इति स्यात्। तथा चेत् कश्चन क्लेशः आगतः। उपदेशे अन्त्यं हल् इति स्यात्। एतावत्पर्यन्तं हल् इत्यस्य निर्वचनं वा अर्थं वा न दत्तवान्। एवम् इत् इत्यस्यापि निर्वचनं वा अर्थं वा न उक्तवान्। सूत्रस्य वस्तुतः अर्थः कः इति चेत् उपदेशे अन्त्यं हल् इति स्यात्। उपदेशे अन्त्यं हल् इति स्यात्। हल् नाम किं? समाधानं नास्ति। वयम् इतः पूर्वं भाषां जानीमः, अतः वयं हलः जानीमः, अचः जानीमः, चिन्ता नास्ति। परं वस्तुतः शास्त्रानुसारेण हल् पदस्य विवरणं न कृतं। हल् नाम किम् इति चेत् तत्र विवरणं नास्ति। एवम् इत् नाम किम् इति चेत् तस्यापि विवरणं नास्ति। तर्हि कथं वयं जानीमः? उपदेशे अन्त्यं विद्यमानं तत् हल् भवति वा न वा इति न जानीमः। यदि हल् स्यात् तर्हि इत्संज्ञकः भवति। यदि हल् न स्यात् तर्हि इत्संज्ञकः न भवति। अतः उपदेशे अन्त्यं हल् स्यात् इति सूत्रार्थवर्णनेन तत्र सन्देहः आगतः। उपदेशे अन्त्यं हल् नाम किम्, इत् नाम किम् इति सन्देहः आगतः। सूत्रेण किमुच्यते? हल् इत्यस्य इत्तिति संज्ञा विधीयते। हल् इत्यस्य इत्तिति संज्ञा विधीयते। उपदेशे अन्त्यं हल् इत्संज्ञकं भवति इति वदति। तर्हि अस्माकं हल् ज्ञानम् आवश्यकम्। यदि हल् इति वयं किमिति वयं जानीमः तदानीं तस्य इत्संज्ञा भवति इति वयं जानीमः। इदानीं हल् इत्यस्य अर्थमेव वयं न जानीमः। अतः एवं रीत्या अन्यदपि सूत्रं वर्तते। तत्र आदिरन्त्येन सहेता इति सूत्रमपि वर्तते। तत्र आदिः अन्त्येन सह इता। अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। अन्त्येन इता सहितः यत्किञ्चित् सूत्रं स्वीकरोतु। अयुण् इत्यादि सूत्रेषु आदौ उक्तवान् खलु येषाम् अन्त्यायितः इति उक्तवान् खलु। अतः अन्ते विद्यमानम् अयुण् इत्यत्र नकारः इत्संज्ञकः इति चिन्तयतु किञ्चित् कालम्। अन्त्येन అంటే अयुण् इत्यत्र अन्ते विद्यमानेन
णकारेण अंचेन इता सहितः आदिः आदिवर्णः ऐ उण्णिचत्र अकारः किं भवति तदानीं णकारेण सहितः अकारः अण् आदिवर्णः अकारः अंचवर्णः णकारः अतः अण् इति भवति अण् इति मध्यगानां तत्र मध्ये वर्तमानानां वर्णानां मध्यगानां नाम मध्ये वर्तमानानां वर्णानां स्वस्य च स्वस्य नाम आदिवर्णस्य च संज्ञा स्यात् इति आदिरञ्चेन सहेत इत्यस्य अर्थः तत्र सूत्र अर्थवर्णने अंत्येन इता सहितः इत्युक्तवान् इत् नाम किं नोक्तवान् हलञ्चमिति उक्तवान् परन्तु तत्र हल्पदार्थज्ञानं विना इत्पदार्थज्ञानं न भवति अत्र आदिरञ्चेन सहायता इति सूत्रे इत्पदार्थज्ञानं विना एतत् कर्तुं न शक्नुमः अण्णिति प्रत्याहारमिति वदन्ति अण्णिति प्रत्याहारः कर्तव्यः इति चेत् अन्ते विद्यमानः णकारः इत्संज्ञकः इति ज्ञानम् आवश्यकम् परन्तु तस्य इत्संज्ञा इति सूत्रेण न ज्ञातम् अस्माभिः केवलं भट्टोजी दीक्षितः येषामञ्च इतः इत्युक्तवान् अतः णकारः इत्संज्ञकः इति वयं चिन्तयामः परन्तु शास्त्रेण हल्पदार्थविवरणं न कृतम् हल्पदार्थविवरणं विना इत्संज्ञकं विहितवान् किमिति हलञ्चं न उपदेशे अंत्यं हल् इति स्यात् इत्युक्तवान् उपदेशे अंत्यं हल् इत्युक्तवान् हल् नाम किम् इति चेत् तत्र समाधानं नास्ति हलः इत्संज्ञा उच्यते परन्तु कः हल् भवति कः न भवति इति वयं न जानीमः शास्त्ररीत्या आदिरञ्चेन सहेत सूत्रं वर्तते तत्र अंत्येन इता सहितः इत्युक्तवान् यदि हल्पदार्थ तत्सूत्रे हलञ्चमिति सूत्रे यदि हल्पदार्थज्ञानं भवति तदानीम् इत्पदार्थज्ञानं भवति हल्पदार्थज्ञानं विना इत्पदार्थज्ञानं न भवति आदिरञ्चेन सहेत इति सूत्रे इत्पदार्थज्ञानं विना तत्र प्रत्याहारं कर्तुं न शक्नुमः एवञ्च सूत्रद्वयस्य अन्योन्याश्रयदोषः इति वदन्ति इत्पदार्थज्ञानार्थं तत्र गन्तव्यं हलञ्चमिति सूत्रं गन्तव्यं तत्र इत् किम् इति चेत् अंत्यं हल् इत् इत्युक्तवान् तत् समीचीनमेव परम् अंत्यं हल् इत्युक्तवान् तत् हल् भवति वा न वा इति सन्देहः तदर्थम् अत्र आगन्तव्यम् आदिरञ्चेन सहायता प्रत्याहारार्थं प्रत्याहारेण हल्पदार्थज्ञानं भवति अस्माकम् अतः तदर्थम् अत्र आगन्तव्यम् अत्र इत्पदार्थज्ञानं विना प्रत्याहारं कर्तुं न शक्नुमः एवं रीत्या उभयोः सूत्रयोः परस्पर आश्रय दोषः वर्तते अतः किं कृतवन्तः इति चेत् हलञ्चम् इति सूत्रस्य आवृत्तिं कृतवन्तः आवृत्तिः नाम पुनः एकवारम् उच्चारणं हलञ्चं हलञ्चम् इति उच्चारणम् अर्थविवरणार्थं तत्र एकस्य सूत्रस्य हलि अंत्यं हलञ्चम् इति अर्थः अन्यस्य सूत्रस्य उपदेशे अंत्यं हल् इति स्यात् इति तस्य अर्थः पाणिनिमहर्षिः एकमेव सूत्रं लिखितवान् हलञ्चमिति परन्तु अस्माकम् अर्थज्ञानार्थं किं कृतवन्तः
व्याख्यातारः हलञ्चमिति सूत्रस्य आवृत्तिं कृतवन्तः। नाम आवृत्तिः नाम पुनः एकवारम् उच्चारणं हलञ्चम् हलञ्चम्। तत्र आद्यस्य हलञ्चमित्यस्य हलि अंचम हलंचम इति समासः। हलि हल् इति तत्र चतुर्दशं सूत्रं वर्तते। माहेश्वरसूत्रेषु अन्तिमं सूत्रं हल्। तत हलि नाम हल् इति सूत्रे अंत्यम् अन्ते विद्यमानं कः लकारः, सः लकारः इति स्यात् इति अस्य सूत्रस्य अर्थः। आदौ प्रथमस्य अर्थः कः इति चेत् हल् इति सूत्रे अंत्यम् इति स्यात्। नाम हल् इति सूत्रे लकारः वर्तते अंचे, सः लकारः इत्संज्ञकः इति अनेन सूत्रेण बोध्यते। तदानीं किमभवत्? चतुर्दशसूत्रेषु अन्ते विद्यमानं सूत्रं हल्, तत्र अन्ते विद्यमानः लकारः इत्संज्ञकः इति ज्ञातः। इदानीं कश्चन इत्संज्ञकः ज्ञातः खलु, लकारः इत्संज्ञकः। इदानीं हलञ्चमिति सूत्रे किमभवत्? उपदेशे अंत्यं हल् स्यात् इत्यत्र हल् इत्यस्य अर्थज्ञानं न प्राप्तम् इतः पूर्वम्। इदानीं हल् इति प्रत्याहारं कर्तुं शक्नुमः। हल् इति प्रत्याहारं कथं कर्तुं शक्नुमः? आदिरञ्चेन सहेत इति सूत्रेण कर्तुं शक्नुमः। तस्मिन् सूत्रे किं वदति? अन्त्येन इता सहितः आदिः। इदानीं तदनुसारेण अर्थं जानन्तु। अन्त्येन इता, अन्ते विद्यमानेन इता इत्संज्ञकवर्णेन। नाम चतुर्दशे सूत्रे नाम हल् इति सूत्रे अन्ते विद्यमानः लकारः, सः इत्संज्ञकः इति इतः पूर्वम् उक्तवान्। अतः अन्त्येन इता इत्संज्ञकवर्णेन अत्र लकारः स्वीकुर्वन्तु। लकारं लकारेण इता सहितः आदिः। इदानीम् अस्माकं हल् पदार्थज्ञानम् आवश्यकम्। अतः हकारं स्वीकुर्वन्तु। हकारः तत्र हयवरटि सूत्रे आदौ वर्तते, सः तं हकारं स्वीकुर्वन्तु। हकार अत्र लकारेण योजना हल्। हयवरटि सूत्रे हकारं स्वीकृत्य हल् इति चतुर्दशसूत्रे विद्यमानं लकारं स्वीकृत्य हल् इति प्रत्याहारं कुर्मः। तदानीं किं भवति? हयवरटि सूत्रे हकार प्रभृति हल् इति सूत्रे लकार पर्यन्तं मध्ये ये विद्यमानाः ते सर्वे अपि हलः इति ज्ञानं वयं प्राप्नुमः। इदानीं हल् पदार्थज्ञानम् आगतः। हल् इति प्रत्याहारेण हकार हयवरटि सूत्रे हकार प्रभृति हल् इति सूत्रे लकार पर्यन्तं ये ये वर्णाः सन्ति ते सर्वे हलः इति वयं जानीमः। तदनन्तरं हलञ्चमिति सूत्रस्य अर्थं जानन्तु। उपदेशे अंत्यं हल् इति स्यात्। इदानीम् अस्माकं हल् पदार्थज्ञानं वर्तते। अतः उपदेशे नाम पाणिनिना प्रथमोच्चारणम् इत्यर्थः, आद्योच्चारणम्। अतः आद्योच्चारणसमये अंत्यं हल्। इदानीं हलः वयं जानीमः। अंत्यं हल् इत्युक्ते अय् उण् इत्यत्र नकारः, ऋलुक् इत्यत्र ककारः, अय् उच् इत्यत्र चकारः, एवं रीत्या एते वर्णाः हल् इति प्रत्याहारे वर्तन्ते। अतः हल् इति प्रत्याहारज्ञानेन वयं हलः जानीमः। अतः उपदेशे अंत्यं हल् यत्र यत्र वर्तते तत् इत्संज्ञकं भवति। नाम अय् उण् इति सूत्रे नकारः हल् अंत्यं भवति, अतः तद् इत्संज्ञकः। ऋलुक् इति सूत्रं, तत्र अन्ते ककारः,
ककारः हल्, अतः ककारः ऋलुक्किच्यत्र ककारः इत्संज्ञकं भवति। एवं रीत्या तत्र चतुर्दशसूत्रेषु अन्ते विद्यमानानां हलाम् इत्संज्ञा सिद्धा। तत्र अतः अत्र यदि हलन्त्यमिति सूत्रस्य उपदेशे अन्त्यं हलित् स्यात् इति अर्थमेव स्वीकुर्मः, तदानीम् अस्माकं सूत्रद्वयस्य अन्योन्याश्रयदोषः भवति। अतः तद् निवारणार्थं व्याख्यातारः किं कृतवन्तः, हलन्त्यमिति सूत्रस्य आवृत्तिं कृतवन्तः। अतः तस्य प्रथमस्य अर्थमत्र दत्तवान्। हलन्त्यं हल् इति सूत्रे अन्त्यमित् स्यात् अदि। हल् इति सूत्रे नाम तत्र चतुर्दशसूत्रेषु अन्तिमं सूत्रं हल् इति। तत्र अन्त्यम् अन्ते विद्यमानं कः लकारः, सः लकारः इत्संज्ञकः स्यात्। हल् इति सूत्रे अन्त्यम् इत् स्यात्। अनन्तरं लकारस्य इत्संज्ञा अस्ति, हल् इति सूत्रे लकारस्य इत्संज्ञा अस्ति इति ज्ञातः। तदनन्तरम् इत्संज्ञकवर्णेन प्रत्याहारः कथं कर्तव्यः इति आदिरन्त्येन सहेता इति सूत्रेण वदति। आदिरन्त्येन सहेता, आदिः अन्त्येन सह इता इति पदच्छेदः। आदिः अन्त्येन सह इता, अन्त्येन इता सह आदिः, तत्रैव वर्तन्ते पदानि सर्वाणि अपि। अन्त्येन इता सह आदिः, अन्त्येन इता सह नाम अन्त्ये विद्यमानेन इत्संज्ञकवर्णेन सहितः आदिवर्णः इत्यर्थः। आदिवर्णः किं भवति इति चेत् तस्य विवरणं ददाति। अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। अन्त्येन इता सहितः आदिः मध्यगानां, मध्यगा मध्ये गच्छन्ति इति मध्यगाः नाम तत्र ये वर्णाः आदि अन्तयोः मध्ये ये वर्णाः वर्तन्ते ते सर्वेपि मध्यगाः इत्युच्यन्ते। अतः मध्यगानां नाम मध्ये वर्तमानानां स्वस्य आदिः स्वपदेन आदिः स्वीक्रियते। वाक्ये कर्ता आदिः, इता तृतीयान्तम्, अन्त्येन इता इति तृतीयान्तम्, आदिः प्रथमान्तम्। तत्र तृतीयान्तेन साकं प्रथमान्तम् उच्यते। अप्रधानस्य तृतीया विभक्तिः भवति व्याकरणशास्त्ररीत्या। प्रधानस्य प्रथमा विभक्तिर्भवति कर्तुः। अतः आदिः कर्ता वाक्ये। आदिः अन्त्येन सहितः, तद् विशेषणम्। अन्त्येन इत्संज्ञकवर्णेन सहितः आदिः, आदिवर्णः, मध्यगानां मध्ये विद्यमानानां वर्णानां स्वस्य नाम आदेः आदिवर्णस्य च संज्ञा स्यात्। मध्यगानाम् इत्युक्तवान् खलु, अतः आदिवर्णस्य न भवति वा इति सन्देहः आगच्छति। अतः स्वस्य आदिवर्णस्य च संज्ञा भवति। अयं प्रत्याहारशब्देन व्यवह्रियते, तदपि वदति। इदानीं किं भवति, हल् इति सूत्रे लकारम् इत्संज्ञकवर्णः इत्युक्तवान्। अतः अन्ते विद्यमानः इत्संज्ञकवर्णः लकारः, तेन सह आदिः। अस्माकम् इदानीं हल्पदार्थज्ञानम् आवश्यकम्। अतः हकारं स्वीकुर्वन्तु, हयवृडिच्यत्र हकारम्। अतः अन्ते विद्यमानेन लकारेण सहितः आदिः हकारः,
नाम हल् इति लकारेण सहितः हकारः इत्युक्तौ हल् इति। हल् इति मध्यगानां नाम या वाराला या मागाण इत्यादीनां वर्णानां स्वस्य आदिवर्णस्य नाम हकारस्य च संज्ञा स्यात्। एवं रीत्या हकारात् प्रभृति हल् इति सूत्रे लकारपर्यन्तं ये वर्णाः सन्ति ते सर्वे अपि हलः इति इदानीं वयं जानीमः। तर्हि किं भवति पश्यन्तु। हलन्त्यम् अनन्तरं नाम आवृत्तिः कृता इत्युक्तं खलु। प्रथमस्य हल् इति सूत्रे अन्त्यमित् स्यात् इत्युक्तवान्। द्वितीयस्य इदानीं वर्णयति। हलन्त्यम् उपदेशे अन्त्यं हलि स्यात्। उपदेशे नाम आद्युच्चारणे उपदेश आद्योच्चारणम् इति अत्रैव अनुपदमेव वदति। प्रथमतः शास्त्रकारेण यदा उच्चारणं कृतं तद् आद्योच्चारणम् उपदेशः इति भवति। उपदेशे अन्त्यं हल् अन्ते विद्यमानः हल् इत्संज्ञकः भवति। इदानीं तत्र 14 सूत्राणि उपदेशशब्देन उच्यते। एवम् अष्टाध्यायी सर्वमपि उपदेशशब्देन उच्यते। कुत इति चेत् पाणिनिमहर्षिणा उक्तं तत्पूर्वम् एतानि सूत्राणि केनापि नोक्तानि। एतानि सर्वाण्यपि पाणिनिना उक्तानि। अतः सर्वाण्यपि सूत्राणि तत्र विद्यमानानि आगमप्रत्यय आदेशाः एते सर्वे अपि उपदेशशब्देन उच्यन्ते। अतः येषु 14 सूत्रेषु उपदेशे अन्त्यं हल् प्रतिसूत्रम् अन्ते एकः हल् वर्तते। अतः अन्त्यं हल् इत्संज्ञकं भवति। इतः पूर्वं हल् पदार्थज्ञानम् अस्माकम् आगतम्। आदिरञ्चेन सहेता इत्यनेन हल् प्रत्याहारः साधितः। हल् प्रत्याहारेण हल् पदार्थज्ञानम् अस्माकम् आगतम्। इदानीम् इत्पदार्थज्ञानं भवति। कथम्? उपदेशे एवम् अयुणित्यादि सूत्रेषु अन्त्यं हल् अन्ते विद्यमानः यः हल् सः इत्संज्ञकः भवति। अतः अयुण् इत्यत्र णकारः इत्संज्ञकः, ऋलुक् इत्यत्र ककारः इत्संज्ञकः, एवोङ् इत्यत्र ङकारः इत्संज्ञकः, अयौ इत्यत्र चकारः इत्संज्ञकः। एवं रीत्या उपदेश आद्योच्चारणम्। उपदेशः नाम किम् इति चेत् आद्योच्चारणम्। अत्र आद्योच्चारणं नाम पाणिनिमहर्षिणा प्रथमतः यदुच्चरितं तद् आद्योच्चारणं भवति। किञ्चित् स्पष्टार्थम् उपदेशशब्देन के उच्यन्ते इति विषयं प्राचीनाः उक्तवन्तः। धातुसूत्रगणोनादि वाक्यलिङ्गानुशासनम् आगमप्रत्ययादेशाः उपदेशाः प्रकीर्तिताः इति तेषां किञ्चित् विवरणं कृतम्। उपदेशशब्दस्य धातुगणः वर्तते। तत्र विद्यमानाः धातवः सर्वेपि उपदेशशब्देन उच्यन्ते। सूत्र एवम् अष्टाध्याय्यां विद्यमान सूत्राणि सर्वाण्यपि धातुसूत्रगण। तत्र गणाः वर्तन्ते, समूहाः। नाम एकमेव कार्यं बहूनां शब्दानां यदा आगच्छति तदा तान् सर्वान् अपि एकगणरूपेण कृत्वा पाणिनिः विधानं करोति, कार्यविधानं करोति। शकन्ध्वादिषु पररूपं वाच्यम् इति सूत्रं वर्तते। नाम शकन्ध्वादयः एकः गणः, तत्र विद्यमानानां शब्दानां सर्वत्रापि
तत्र पररूपं भवति इति विधानं करोति। अतः यत्र यत्र पररूपं दृश्यते तेषां समासानाम् अत्र एकत्र सम्मिलीकृत्य गणः कृतः। अतः शकन्दवादिगणः इति वदन्ति। एवं रीत्या सर्वादिगणः, सर्वादीनि सर्वनामानि इति लिखति। सर्वादिगणे विद्यमानानां सर्वेषामपि सर्वनाम इति संज्ञा अस्ति। एवं रीत्या अतः गणे विद्यमानानां शब्दानामपि उपदेशत्वं भवति। एवम् उणादयः, शाकटायनः उणादिसूत्राणि विरचितवान्। तानि पाणिन्याचार्यः अपि अङ्गीकृतवान्। अतः उणादयः अपि उपदेशशब्देन उच्यन्ते। वाक्य वाक्यं नाम अत्र वार्तिकं। कात्यायनः वार्तिकानि विरचितवान्। अतः तान्यपि अत्र उपदेशशब्देन स्वीक्रियन्ते। लिङ्गानुशासनं, पाणिनिः लिङ्गानुशासनं लिखितवान्। नाम केषां शब्दानां किं लिङ्गं भवति इति विवरणं दत्तवान् तत्र। अतः लिङ्गानुशासने विद्यमानानां शब्दानामपि उपदेशत्वं वर्तते। आगम प्रत्यय आदेशाः, आगमाः पाणिनिना क्वचित् आगमाः विहिताः, आदेशाः विहिताः, एवं प्रत्ययाः विहिताः। अतः आगम प्रत्यय आदेश एतेषामपि उपदेशसंज्ञा भवति। एवं रीत्या उपदेशशब्दस्य विवरणं प्राचीनैः दत्तम्। आद्योच्चारणम् इति सिद्धान्तः, परन्तु आद्योच्चारणम् इति उक्तमात्रेण स्पष्टतया अस्माभिः ज्ञातुं न शक्यते इति कृत्वा तेषां विवरणम् एवं रीत्या दत्तं। धातुसूत्रगणोणादि वाक्यलिङ्गानुशासनम् आगम प्रत्ययादेशाः उपदेशाः प्रकीर्तिताः इति। नाम सुलभतया ज्ञातुं, वस्तुतः सिद्धान्तः न, तथापि अस्माभिः सुलभतया ज्ञातुं शक्यते इति कृत्वा तं श्लोकं सर्वैरपि उच्यते, अहमपि उक्तवान्। भवतु। एवं हलञ्चमिति सूत्रस्य आवृत्य तत्र एकस्य हलिति सूत्रे अञ्चमित् स्यात् इति अर्थवर्णनेन आदिरञ्चेन सहेता इति सूत्रस्य अर्थः ज्ञातः। तदनन्तरं द्वितीयस्य हलञ्चमित्यस्य उपदेशे अञ्चं हलिः स्यात् इत्यनेन इत्संज्ञा ज्ञाता। एवं अन्योन्याश्रयदोष परिहारार्थं हलञ्च सूत्रस्य आवृत्तिः कृता व्याख्यातृभिः। अनेन अस्माकं किं सिद्ध्यति इति चेत् वदति। ततः अण् अच् इत्यादि संज्ञा सिद्धौ इदानीं वयं प्रत्याहारं कर्तुं शक्नुमः। अतः ये वर्णाः आवश्यकाः यत्र यत्र तेषां ज्ञानार्थं वयं प्रत्याहारं कर्तुं शक्नुमः। अण् इत्युक्ते ऐ उण् इत्यत्र अण्, अकार णकारयोः मेलनम्। एवम् अच् इत्युक्ते चकारेण अकारस्य मेलनम्, अच् इति। एवं रीत्या क्वचित् अट् इति वदति। अट् ऐ उण् इत्यत्र अकारः, हयवर् इत्यत्र टकारः भवति। अतः टकारेण इत्संज्ञकवर्णेन सहितः अकारः, तदानीम् अट् भवति। एवं रीत्या पाणिनिविरचितसूत्रेषु एतेषां प्रत्याहाराणाम् उपयोगः अस्ति। सुलभतया संक्षेपेण सूत्ररचनार्थम् एतां पद्धतिम् अनुसृतवान्। अनन्तरम् उपदेशे अजनुनासिकयित्, एतत् सूत्रद्वयेन हलाम् इत्संज्ञा ज्ञाता। इदानीम् अचाम् इत्संज्ञा वदति। उपदेशे
अजनुनासिकः इत् उपदेशे उपदेशपदार्थः इतः पूर्वम् उक्तवान् आद्योच्चारणे अथवा धातुसूत्रादिषु उपदेशे अनुनासिकः अच् इत् इत्संज्ञकः भवति। उपदेशे अनुनासिकः अच् इत्संज्ञकः भवति। साधारणतः वयम् अनुनासिकः इति शब्दस्य अर्थं वयं जानीमः। नासिक सहायेन ये वर्णाः उच्यन्ते ते अनुनासिकाः इति वदन्ति। अतः यत्र अनुनासिकः अच् भवति सः अच् इत्संज्ञकः भवति। उपदेशे अनुनासिकः अच् इत्संज्ञकः भवति। प्रतिज्ञानुनासिक्याः पाणिनीयाः। इदानीं कश्चन सन्देहः आगतः। कुत इति चेत् तत्र विद्यमानः आगमे अथवा आदेशे अथवा धातौ विद्यमानः अच् अनुनासिकः भवति वा न वा इति इदानीं वयं ज्ञातुं न शक्नुमः। कुत इति चेत् प्राचीनकाले उच्चारणरूपेण गुरुमुखतः उच्चारणरूपेणैव विद्याभ्यासः आसीत्। तदानीं शिष्याणां गुरोः उच्चारणश्रवणेन अनुनासिकः वा अननुनासिकः वा नाम अयम् अच् अनुनासिकः भवति अयं न भवति इति ज्ञातुं शक्यते। कुतः उच्चारणेन एव अनुनासिकज्ञानं भवति। नासिकया उच्चारणम् आवश्यकं खलु, तदानीमेव सः अनुनासिकः भवति वा न वा इति अस्माभिः ज्ञायते। प्राचीनकाले गुरुमुखतः शिष्याः विद्यां प्राप्नुवन्ति स्म। अतः गुरोः उच्चारणश्रवणेन यत्र अनुनासिकः अस्ति यत्र नास्ति इति ते ज्ञातुं शक्नुवन्ति। परन्तु इदानीन्तने काले सः गुरुशिष्यपरम्परा नष्टा, तादृशविद्याविधानं नष्टम्। इदानीं वयं कथं जानीमः? केवलं व्याख्यानुसारेण एव जानीमः। व्याख्यातारः अत्र अयम् अच् अनुनासिकः अतः एवं भवति इति ते लिखन्ति, तद्वारा वयं जानीमः। एवं व्याख्यातारः कथं जानीयुः इति चेत् ते गुरुशिष्यपरम्परया पाणिनेः शिष्याः तच्छिष्याणां शिष्याः एवं गुरुशिष्यपरम्परया पूर्वजनाः प्राचीनाः ज्ञातवन्तः। ते ज्ञात्वा व्याख्यां लिखितवन्तः। तद्वारा अस्माभिः एतद् अनुनासिकज्ञानं भवति। अतः अत्र भट्टोजी दीक्षितः एवं लिखति, प्रतिज्ञानुनासिक्याः पाणिनीयाः। पाणिनीयाः पाणिनेः शिष्याः प्रतिज्ञानुनासिक्यं दे प्रतिज्ञातम् आनुनासिक्यं प्रतिज्ञायते इति प्रतिज्ञा प्रतिज्ञा अनुनासिक्यं येषां ते प्रतिज्ञानुनासिक्याः। नाम अनुनासिकज्ञानं पाणिनेः शिष्याणां वर्तते इति तात्पर्यम्। अनुनासिकस्य भावः आनुनासिक्यम्। अतः प्रतिज्ञा नाम सम्यक् ज्ञातं। प्रतिज्ञातं नाम निश्चयेन ज्ञातम् आनुनासिक्यं येषां ते प्रतिज्ञानुनासिक्याः तादृशाः पाणिनीयाः पाणिनिशिष्याः। अतः एते व्याख्यातारः
गुरुशिष्यपरम्परया पाणिनेः शिष्याः भवन्ति। अतः पाणिनेः शिष्याः अनुनासिकं जानन्ति। अतः शिष्याणाम् अनुनासिकज्ञानं वर्तते, पुनस्तच्छिष्याणाम् अनुनासिकज्ञानं वर्तते। एवं परम्परया इदानीं ये व्याख्यातारः सन्ति तेषामपि तद् आनुनासिकज्ञानं वर्तते। अतः आनुनासिकज्ञानं नष्टं नास्ति इति वक्तुम् इदं वाक्यं लिखितवान् भट्टोजी दीक्षितः। प्रतिज्ञानुनासिक्याः पाणिनीयाः नाम पाणिनेः शिष्याः आनुनासिक्य ज्ञानवन्तः। अतः तद्रीत्या वयमपि इदानीम् आनुनासिकज्ञानं प्राप्तुं शक्नुमः इति तात्पर्यम्। अनन्तरम् इतः पूर्वं लण् सूत्रे अकारश्च इत्युक्तवान्। लण् इति सूत्रे लकारोपरि विद्यमानः अकारः इत्संज्ञकः इत्युक्तवान् खलु। तस्य विवरणं ददाति। लण् सूत्रस्थ अवर्णेन सह उच्चार्यमाणः रेफः रलयोः संज्ञा। लण् लकारोपर अकारः वर्तते। हयवरट् इति सूत्रे हयवरट्, तत्र रट् इत्यत्र रेफं स्वीकुर्वन्तु। लण् इत्यत्र लकारोपरि विद्यमानम् अकारं स्वीकुर्वन्तु। अतः ऋ प्लस् अ र इति किं भवति? हयवरट् इत्यत्र रा इति स्वीकृतं ऋ, तदनन्तरम् अट् वर्तते, अकारः उच्चारणार्थः, टकारः इत्संज्ञकः, अनन्तरं लण् इत्यत्र लकारः, तदुपर अकारः, रेफ अकारयोः मेलनेन र इति भवति। रा इति रलयोः संज्ञा, रेफलकारयोः संज्ञा। अंत्येन इता सहितः आदिः, आदिरञ्चेन सहित इत्यत्र किमुक्तम्? अंत्येन इता सहितः, तत्र ला इति एतावत्पर्यन्तमेव स्वीकृतवान्। अतः तत्र अकारः इत्संज्ञकः, तेन सह उच्चार्यमाणः आदिः रेफः नाम रा इति। रा इति कश्चन प्रत्याहारः, रप्रत्याहारः इति वदन्ति। तेन रेफलकारयोः संज्ञा भवति। रा इत्यनेन द्वौ उच्यन्ते रेफलकारौ, तदेव लिखितं तत्र। लण् सूत्रस्थ अवर्णेन सह, अवर्णं तत्र अवर्णः इत्संज्ञकः कथं भवति इति चेत् उपदेशे अजनुनासिक इत् इति सूत्रेण तत्र उपदेशे विद्यमानः अकारः अनुनासिकः अच् अकारः इत्संज्ञकः इति वक्तुं शक्यते। अतः लण् सूत्रस्थ अकारः इत्संज्ञकः, तेन सह उच्चार्यमाणः रेफः नाम रा इति, सह उच्चार्यमाणः रेफः रलयोः संज्ञा, रेफलकारयोः संज्ञा भवति इति तात्पर्यम्। नाम उपरि उपरि सूत्रस्य एकस्यचित् सूत्रस्य अर्थविवरणसन्दर्भे रा इत्यनेन रेफलकारयोः स्वीकरणम् आवश्यकम् आसीत्। अतः तदर्थम् अयं प्रत्याहारः कल्पितः, रा इति प्रत्याहारः। अकारम् इत्संज्ञकवर्णत्वेन स्वीकृत्य अकारेण सह उच्चरितः रेफः, अकारेण सहितः रेफः रा भवति। अतः रा इति प्रत्याहारः रेफलकारयोः संज्ञा भवति इत्युक्तवान्। तत्र उपरि उपरि व्याकरणशास्त्रम् अभ्यस्तुं प्रयत्नं येषां वर्तते, जिज्ञासवः, तेषां विषये अयं मुख्यः विषयः। भट्टोजी दीक्षितस्य अभिप्राये रा इति प्रत्याहारः अस्ति, तेन रेफलकारयोः संज्ञा अस्ति।
परन्तु तदनंतर व्याख्यातारः नागेशादय मुख्यतः नागेशभट्टुः सः इमं प्रत्याहारं न अंगीकरोति। अतः उभयोरपि तत्र मतभेदः आगतः। दीक्षित अभिप्रायेण लण् इति सूत्रे अकारः इत्संज्ञकः तेन रप्रत्याहारः निर्मितः तेन रा इत्यनेन रेफलकारयोः संज्ञा भवति इति दीक्षितः व्याख्यानं करोति। अनन्तरं नागेशः एतत् तिरस्करोति, तदन्यत् तदिदानीं मास्तु, अत्र एतदेव आवश्यकम् अस्माकं भवति। सूत्रस्थ अवर्णेन लणसूत्रस्थ अवर्णेन सह उच्चार्यमाणः रेफः रलयोः संज्ञा प्रत्याहारेषु इतां न ग्रहणम्। एतत् इतः पूर्वं प्रत्याहारः कथं कर्तव्यः इति ज्ञातः। अण् प्रत्याहारः, अच् प्रत्याहारः। अच् प्रत्याहारं स्वीकुर्वन्तु। तत्र अय् उण् इत्यत्र नकारः वर्तते, ऋलुक् इत्यत्र ककारः वर्तते। अतः नकारककारयोः अचित्वं भवति वा? नाम अच् प्रत्याहारे वर्तते खलु, नकारः ककारः अपि अच् प्रत्याहारे अस्ति। अतः मध्यगानां स्वस्य संज्ञा स्यात् इति नियमेन अकारात् आरभ्य चकारपर्यन्तं ये ये वर्णाः सन्ति ते सर्वे अचः भवेयुः। तर्हि नकारस्य अचित्वं भवति। अयि उण् इत्यत्र नकारस्य, ऋलुक् इत्यत्र ककारस्य अचित्वं भवति। कथं व्यवस्था इति चेत् लिखति प्रत्याहारेषु इत्संज्ञकवर्णानां ग्रहणं न भवति। अच्चिति प्रत्याहारः। अतः प्रत्याहारे ये इत्संज्ञकवर्णाः विद्यन्ते, नाम अयि उण् इत्यत्र नकारः इत्संज्ञकवर्णः, ऋलुक् इत्यत्र ककारः इत्संज्ञकवर्णः। हलञ्चमिति सूत्रेण उक्तं खलु, उपदेशे अंचम हिलित् स्यात् हलित् स्यात्। अतः अयि उण् इत्यत्र नकारः इत्संज्ञकः, ऋलुक् इत्यत्र ककारः इत्संज्ञकः, एवोच् इत्यत्र चकारः इत्संज्ञकः। एवं प्रत्याहारे ये इत्संज्ञकवर्णाः सन्ति तेषां ग्रहणं न भवति इत्युक्तवान्। अतः प्रत्याहार अनुरोधेन अट् इति प्रत्याहारः भवति। तत्र टकारपर्यन्तं वर्णाः सन्ति, मध्ये ये हल् वर्णाः सन्ति तेषाम् अट् इति प्रत्याहारेण ग्रहणं न भवति। प्रत्याहारे विद्यमानानाम् इत्संज्ञकवर्णानां ग्रहणं न भवति। कथं ज्ञायते एतेषां वर्णानाम् इत्संज्ञकवर्णानां ग्रहणं न भवति इति कथं ज्ञायते इति चेत् वदति अनुनासिकः इत्यादि निर्देशात्। पाणिनिमहर्षिः अनुनासिकः सूत्रे उपदेशे अजनुनासिकयित् इति अनुनासिक शब्दं प्रयुक्तवान्। तत्र अच् प्रत्याहारं स्वीकुर्वन्तु। अच् प्रत्याहारे अयि उण् ऋलुक् ककारः वर्तते। ककारः यदि अच् भवति तदानीम् अनुनासिक इत्यत्र ककारः अच् भवेत्। यदि ककारः अच् भवति पूर्वं विद्यमानः इकारः अनुनासिक सी इत्यत्र इकारः वर्तते, इकारस्य ककारस्य अच्त्वे अच्परकत्वं भवति। इकारस्य अच्परकत्वे इको एणचीति अणादेशः स्यात्, नाम इकारस्य स्थाने यकारः भवेत्। परन्तु पाणिनिः तथा न कृतवान्, अनुनासिक इत्येव प्रयुक्तवान्। तेन प्रयोगेण किं ज्ञायते? ककारः अच् न भवति इति ज्ञायते। यदि ककारः अच् स्यात् तत्र एणादेशः अवश्यं भवेत्। तत्र एणादेशः न दृश्यते, पाणिनिना न कृतः। अतः ककारः अच् न भवति इति ज्ञायते। ककारः अच् न भवति इति कथं वक्तुं शक्यते? ककारः अच् प्रत्याहारे वर्तते, अपि च ककारः इत्संज्ञकः। अतः प्रत्याहारे विद्यमानानाम् इत्संज्ञकानां ग्रहणं न भवति इत्युक्तं। तेन अच् प्रत्याहारे विद्यमानः
ककारः इत्संज्ञकः, अतः इत्संज्ञकानां न ग्रहणम् इत्युक्तम्, अतः ककारः अचु भवति। एवम् अयुगुणिचित्र नकारः अचु न भवति। अतः प्रत्याहारे विद्यमानानाम् इत्संज्ञकानां ग्रहणं न भवति अनुनासिकः इति प्रयोगात् निर्देशात्। न हि अत्र ककारे परे अचकार्यं दृश्यते। अत्र सी चित्र इकारस्य ककारे परे अचकार्यं नाम अचः अचिपरे यत् कार्यं भवेत् तत् न दृश्यते। यदि ककारः अच् स्यात् अच्परकत्वेन इकारस्थाने यणादेशः भवेत्, तत् न दृश्यते। अतः ककारः अच् न भवति इति वक्तव्यम्। आदिरन्त्येन सहेता इत्येतत् सूत्रेण कृताः संज्ञाः प्रत्याहारशब्देन व्यवह्रियन्ते। आदिरन्त्येन सहेता इत्यत्र प्रत्याहारः कर्तव्यः इत्युक्तवान् खलु, तत् प्रत्याहारशब्देन उच्यन्ते। हल्, अक्, अच्, अण् एते सर्वेपि प्रत्याहारशब्देन उच्यन्ते। आदिरन्त्येन सहेता इति सूत्रं प्रत्याहारघटकसूत्रं, नाम प्रत्याहारः कथं कर्तव्यः इति तत् सूत्रेण उच्यते। अतः तेन सूत्रेण क्रियमाणाः संज्ञाः प्रत्याहारशब्देन उच्यन्ते। प्रत्याहारशब्दस्य व्युत्पत्तिः कश्चन वर्तते। प्रत्याह्रियन्ते संक्षिप्यन्ते अनेन इति प्रत्याहारः, नाम वर्णानां संक्षेपः तत्र क्रियते। अचां वर्णन संदर्भे अचः इति वदति। तत्र आ इ उ रु लु ए ओ ऐ औ इति सर्वेषां लेखनं न भवति, केवलम् अच् इत्येतन्मात्रेण सर्वेपि अचः उच्यन्ते। नाम संक्षेपतया अचां ग्रहणम् अच् इति प्रत्याहारेण क्रियते। अतः वर्णाः संक्षिप्यन्ते, अत्र प्रत्याह्रियन्ते संक्षिप्यन्ते अनेन इति प्रत्याहारः। अतः अत्र आदिरन्त्येन सहेता इत्यनेन क्रियमाणाः संज्ञाः अण्, अच्, अक् इत्यादयः सर्वे अपि प्रत्याहारशब्देन उच्यन्ते, व्यवह्रियन्ते। ऊकालो झ्रस्वदीर्घप्लुतः। एतावत्पर्यन्तम् अलम्। ये केचन सन्देहं प्रष्टुम् इच्छन्ति, इदानीं ते पृच्छन्तु। सर्वे निश्शब्दं तिष्ठन्ति। अहं पृच्छामि किं महोदय? చెప్పండి. अत्र हल् इति स्वीकुर्मः चेत् प्रत्याहारस्य विषये लङ् इत्यस्य अपि लकारः तिष्ठति खलु, लकारद्वयं दृश्यते इति मम मनसि एकं चिन्तनं वर्तते। कौमुद्यां तस्य समाधानं किमपि अस्ति वा इति? अन्ते नास्ति खलु। हा, अन्त्यवर्णः एव केवलं अन्ते विद्यमान हलन्त्यम् उपदेशे अन्त्यं हल् इति स्यात् खलु। ओ एवम् एवम् अस्तु। एव हकारः उभयत्र वर्तते। हयवर् इत्यत्र हकारः वर्तते, हल् इत्यत्र पुनः हकारः वर्तते। आम् आम्, तत्र प्रयोजनं वर्तते। आगमने तत्र यदा आवश्यकं तदानीं वदामि, इदानीं मास्तु। अस्तु अवगतम् अवगतम्। महोदय, रा प्रत्याहारः विषये किञ्चित् विवरणं ददातु। आनुनासिक्यं वा? रा प्रत्याहारः, रा प्रत्याहारः विषये रप्रत्याहारः। रप्रत्याहारः तत्र वस्तुतः आदिरन्त्येनैचेन अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य संज्ञा स्यात् इति प्रत्याहारसूत्रं वर्तते। तेन अन्त्येन इता साधारणतया हल् स्वीक्रियते, ऐ उणिचित्रनकारः रुलुकिचित्रककारः। परन्तु अत्र किं कृतं, लण्णिचित्र लकारे उपरि विद्यमानः अकारः उपदेशे अजनुनासिक इत्यनेन इत्संज्ञकः भवति। अतः तेन अकारेण सह हयवर्डिचित्र रेफः स्वीक्रियते। अतः रेफ अकारेण
सः उच्चरितः रेफः रा इति भवति, र् आ रा इति भवति। मध्ये किं वर्तन्ते, र् आदौ र् वर्तते, तदनन्तरम् अकारः, रेफस्य उपरि अकारः, सः उच्चारणार्थः, अनन्तरं टकारः, सः इत्संज्ञकः न स्वीक्रियते, प्रत्याहारे इत्संज्ञकः न स्वीक्रियते खलु। अनन्तरं किं भवति, लण् इत्यत्र लकारः अस्ति, अतः रा इत्यनेन रेफः लकारश्च एतद्द्वौ स्वीक्रियते। అది రల ప్రత్యాహార భవతి సార్, అది రల ప్రత్యాహార భవతి, रप्रत्याहारः रप्रत्याहारः इति वदन्ति। రల్ రల్ రా లా किम् ఇంకా రా లా రా లా राला तत्र लकारोपरि विद्यमान अकारेण प्रत्याहारः क्रियते, अतः रा इति प्रत्याहारः, रा इत्यनेन रेफलकारयोः ग्रहणं तदा। आदौ अण् इति वर्तते, अण् प्रत्याहारं कुर्मः, तत्र किं वर्तते, अयुनि चत्र अकारः आदौ वर्तते, णकारः अन्ते वर्तते, अण् इति कुर्मः, तदानीं किं भवति, अकार इकार उकाराणाम् अण् इत्यनेन स्वीकारः। एवं रीत्या अत्र र् आ रा इत्यनेन रेफलकारयोः ग्रहणं भवति। సో ఆ ప్రత్యాహారం పేర్లు చెప్పినప్పుడు మనం ఇత్సంజ్ఞతో కలిపి చెప్తాం కదా, అణ్ అంటాము, ఆ ప్రత్యాహారం మనం అణ్ అంటాం కదా. అలాగే ఇప్పుడు లా మీద అకారం ఇత్సంజ్ఞగా తీసుకున్నట్టయితే దాన్ని రల ప్రత్యాహారం అనకుండా రా ఎందుకన్నారు? లా అంటలేదు, ఇత్సంజ్ఞక వర్ణాన్నే ఉచ్చరిస్తున్నాం. లా మీదున్న అకారం ఇత్సంజ్ఞక వర్ణం అని చెప్పి ఇక్కడ రేఫని అక్కడ అకారాన్ని కలిపి రా అంటున్నాం, రా ప్రత్యాహారం. ఒక అర్థమైంది. అదే ఇంకా ఏమైనా ఉన్నాయా సందేహాలు? సంజ్ఞా ప్రకరణం సరే, మననం చేయండి. ఇంకా ఏదైనా అయితే మళ్ళీ వారం వచ్చినప్పుడు అప్పుడు చూద్దాము. కొంత ముందుకు జరిగిన తర్వాత, కొంత ముందుకు పాఠం వెళ్ళిన తర్వాత అప్పుడు సందేహాలు ఏమైనా ఉంటే ఓసారి మళ్ళీ పునశ్చరణ చేసుకోవచ్చు. గురుగారు ఎన్ని రోజులకు అర్థమైంది గురుగారు, అచ్చులు హల్లులు అని ఎందుకంటారు తెలుగులో వర్ణమాలలో? దీనివల్లే ఇప్పుడు అర్థమైంది గురుగారు, లైట్ ఇప్పుడు వెలిగింది. ఎందుకంటే లేకపోతే ఆ ఈ ఊ అని ఉన్నాయి కదా, వాటికి అచ్చనే పేరు ఎందుకు వచ్చింది? అలాగే కాకా కాకా అని ప్రారంభిస్తాం హల్లులు చెప్పమంటే, కానీ హల్లు అంటున్నాం. ఎందుకన్నారంటే ఈ పాణిని రాసిన సూత్రాల్లో అచ్చు ప్రత్యాహారంలో ఏ వర్ణాలు ఉన్నాయో వాటిని అచ్చులని, హల్ అనే ప్రత్యాహారంలో ఏ వర్ణాలు ఉన్నాయో వాటిని హల్లులని అన్నారు. గురుగారు థ్యాంక్ యూ సో మచ్. గురుగారు సంజ్ఞా ప్రకరణంలో ఫాలో అయ్యేది, ఇప్పుడు ఫాలో అయ్యేది సిద్ధాంత కౌముది సరిపోతుందా, లేకపోతే అదే వైయాకరణ సిద్ధాంత కౌముది అదే ముఖ్యం అంతే. ఏదైనా చిన్న చిన్న విషయాలు ఎక్కడైనా వ్యాఖ్యానంలో వచ్చినవి చెప్పినా పర్వాలేదు, మీరు అది ఆ చిన్న విషయం ఒకటి నోట్ చేసుకుంటే చాలు. ముందు మనకు అర్థం కావాలి, మూలం అయిన తర్వాత వ్యాఖ్యానం. సరే, ఇంకా శ్రీకర్ గారు ఇంకా ముగి